मूलमदशाकम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदविदधश्चोर्ध्वं प्रसुता तस्य शाखा गुणप्रवृद्धा विषयप्रवाला अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्य ततोपलभते नान्तो न चान्दिन्य च सम्प्रतिष्ठा अश्वत्थमेन श्रीरूढमूलन्मसङ्गशास्त्रेण दृढेन चेद ततः तत्प्रमार्गितव्यं यस्मिन् गतानि निवर्तन्ते भूय त्वमेव चाद्यं पुरुषं प्रपद्ये यत् प्रवृत्ति प्रसुता पुराणी निर्माणमोहाजितसङ्कदोषाध्यात्मनित्वा विनिवृत्तकामा द्वन्द्वैर्मुक्ता सुखदुःखसंज्ञैर्गच्छन्तु मूढापदमव्ययं तत् न तद्भासते सूर्यनशङ्को न पावको यद्गत्वा न निवर्तन्ते तद्धाम परमम ममैवांशो जीवलोके जीवभूत सनातनं मनषष्ट्यानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरमद्वाप्नोति यच्चापि उत्क्रामतीश्वर ऋत्वेतानि संयाति वायुर्गन्धानि आशाय श्रोत्रं चक्षुं पसरं च रसनं घ्राणमेव च दिष्टाय मनिच्छायं विषयानुपसेवते उत्क्रामन्त्रं सितं वापि मुञ्जानं वा गुणमितं विमूढानि पश्यन्ति ज्ञानि चौषज यतं तत्तदात्मानो नैनं पश्यन्ति चेतसा यदादित्यगतं ते च जगद्भासते किल यच्छन्द्रमसि यच्छाग्नो तत्तेजो विद्यमां गामाविषयस्य भूतानि दारयं मोहमोजसा पुष्माणि चौषधि सर्वा सोमो भूत्मा प्रसादनकमहो वैश्वानर भूत्मा प्राणिनं देवमाश प्राणापान समायुक्त पचामन्नं चतुर्विधं सर्वस्य चाहं विधिसमृद्धिष्टो मत स्मृतिस्नो नपोहनं च वेदे च सर्वैरहमेव वेद्यो वेदान्तवृत्वेव विदेव चां द्वामिमो पुरुषो लोकेक्षरक्षाक्षरेव च षडक् सर्वाणि भूतानि कुटस्थोऽक्षर उच्यते उत्तमपुरुषस्त्वन्य परमात्मा तु दारुतयो लोके त्रयमविश्य विवर्तव्य ईश्वर यस्मृतिखमक्षरादपि च तस्मिन् लोके वेदे च प्रादिते पुरुषोत्तम स सर्वविचपस्ति मां सर्वभावेन भारतीति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम 15 अध्याय। धन्यवाद।